बालमुकुन्द पञ्चकस्तोत्रम् अव्यक्तमिन्द्रवरदं वनमालिनं तं पुण्यं महाबलवरेण्य मनादिमीशं दामोदरं जैनमद्वयवेदमूर्तिं बालं मुकुन्दममरं सततं नमामि। गोलोकपुण्यभवने च विराजमानं पीताम्बरं हरिमनन्तगुणादिनाथं राधेशमुच्यतपरं नरकान्तकं तं बालं मुकुन्दममरं सततं नमामि। गोपीश्वरं च बलभद्रकनिष्ठमेकं सर्वाधिपं च नवनीत विलोपि तांगं मायामयं च नमनीय मिलापतिं त बालं मुकुन्दममरं सततं नमामि। पङ्केरुह प्रणयनं परमार्थतत्त्वं यज्ञेश्वरं सुमधुरं यमुनातटस्थं माङ्गल्यभूतिकरणं मथुरादिनाथं बालं मुकुन्दममरं सततं नमामि। संसारवैरिणमदोक्ष जमादिपूज्यं कामप्रदं कमलमाभमनन्तकीर्तं नारायणं सकलदं गरुडध्वजं तं बालं मुकुन्दममरं सततं नमामि। कृष्णस्य संस्तवमिमं सततं जपेद्यः प्राप्नोति कृष्णकृपया निखिलार्थभोगान् पुण्यापवर्ग सकलान् निकामान् निःशेषकीर्तिर्गुणगानवरान् नरः सः।